हरि गोविन्द गोकुलनन्दन गोविन्द। शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति। शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति। शतमानं भवति शतमानकं शतमानं भवति शतायुः शतायुर्भवति शतमानकं शतमानं भवति शतायुः शतमानमिति शतमानं भवति शतायुः शतायुर्भवति शतायुः पुरुषः शतायुर्भवति शतायुः पुरुषः शतायुः पुरुषः शतायुः पुरुषः शतेन्द्रियः पुरुषः शतायुः पुरुषः शतेन्द्रियः शतायुरिति शतायुः पुरुषः शतेन्द्रियः पुरुषः शतेन्द्रिय आयुष्यायुषि शतेन्द्रियः पुरुषः शतेन्द्रिय आयुषि शतेन्द्रिय आयुष्यायुषि शतेन्द्रिय आयुष्येवैवायुषि शतेन्द्रिय आयुष्येव शतेन्द्रिय इति शत इन्द्रियः आयुष्येवैवायुष्यायुष्येवेन्द्रिय इन्द्रिय एवायुष्यायुष्